अडियेन् नमस्कारं। श्रीमन्नारायणीये पञ्चत्रिंशं दशकं श्रीरामचरितवर्णनम् இரண்டாம் பாகம். नीतः सुग्रीवमैत्रीं तदनु हनुमता दुन्दुभेकायमुच्चैः क्षिप्त्वाङ्गुष्ठेन भूयो लुलुवितयुगपत्पत्रिणा सप्तसालान् हत्वा सुग्रीवगातोद्यतमतुलबलं वालिनं व्याजवृत्या वर्षावेलामनैषीर्विरहतरलितस्त्वं मतङ्गाश्रमान्ते सुग्रीवेनानुजोक्त्या सभयमभियता व्यूहितां वाहिनीं तां वृक्षाणां वीक्ष्य दिक्षु धृतमतदयितां मार्गणायावनम्रां सन्देशं चाङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कपिभिरपि तदा त्वत्प्रियासप्रयासैः त्वद्वार्ता कर्णनोद्यद्गरुदुरुजवसम्पाति सम्पाति वाक्य प्रोत्तीर्णार्णोदिरन्तर्नगरि जनकजां वीक्ष्य धत्वाङ्गुलीयम् प्रक्षोद्योद्यानमक्षक्षपनचनरणः सोढबन्धो दशास्यं दृष्ट्वा प्लुष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं दधौ ते त्वं सुग्रीवाङ्गदाधि प्रबलकपिचमु चक्रविक्रान्तभूमि चक्रोऽभिक्रम्य पारे चलति निशिचरेन् द्रानुजा श्रीयमाणः तत्प्रोक्तां शत्रुवार्तां रगसि निशमयन् प्रार्थनापात्यरोष प्रास्ताग्नेयास्त्रतेजस्त्रसदुदधि गिरा लब्धवान् मध्यमार्गम् कीशैराशान्तरोपाहृतगिरिनिकरैः सेतुमाधाप्ययातो यातून्यामर्द्यदंश्रानकशिकरिशिला सालशस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रजेत्रा वेगान्नागास्त्रबद्धः पतगपतिगरुन् मारुतैर्मोचितो भूः सौमित्रिस्त्वत्र शक्ति प्रकृतिखलदशु वातजानीतशैल ग्राणात् प्राणानुपेतो व्यकृणुत कुसृति श्लाघिनं मेघनादम् मायाक्षोभेषु वैभीषणवचनकृत स्तम्भन कुम्भकर्णं सम्प्राप्तं कम्पितोर्वीतलम् अखिलचमू भक्षिणं व्यक्षिणोस्त्वम् गृह्णन् जम्बारि सम्प्रेषितरतकवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य भिन्दन् गलततिमबलाम् अग्निशुद्धां प्रगृह्णन् देवश्रेणीवरो जीवितसमरमृतैरक्षतैरुक्षसङ्गैः लङ्काभर्त्रा च साकं निजनकरमगास् सप्रियः पुष्पकेन प्रीतो दिव्याभिषेकैरयुतसमधिकान् वत्सरान् पर्यरंसीः मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमभ्यहासीः शत्रुघ्नेनार्धयित्वा लवणनिशिचरं प्रार्थय शूद्रपाशं तावद्वाल्मीकिगेहे कृतवसतिरुपासूतसीतासुतौ ते वाल्मीकेस्त्वत्सुतोद्घापितमधुरकृते राज्ञया यज्ञवाटे सीतां त्वय्याप्तु कामे क्षितिमविशदसौ। त्वं च कालार्तितो भूः हेतो सौमित्रिघाती स्वयमत सरयूमग्न निःशेषभृत्यैः साकं नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम् सोऽयं मर्त्यावतारस्तव खलु नियतं मर्त्यशिक्षार्थमेवं विश्लेषार्थिर्निरागस्थयजनमपि भवेत् कामधर्मातिसक्त्या नो चेत् स्वात्मानुभूते क्व नु तव मनसो विक्रिया चक्रपाणे सत्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनु व्याधितापान्। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्द गोविन्द।